नमस्काराः सुहृदः। अद्य त्रयश्चत्वारिंशदधिकशततमे पाठे भवतां सर्वेषां श्रोतॄणां स्वागतमस्ति। विगते पाठे मिद धातोः लिटि लकारे रूपाणि साधितानि, सर्वाणि च रूपाणि निगदितानि। ततः अग्रे लुट् लकारम् आरभ्य रूपाणि वक्तव्यानि। लुटि मेदिता, लिटि मेदिष्यते, लोटि मेदताम्, लङि अमेदत, विधिलिङि मेदेत, आशीर्लिङि मेदिशिष्ट। लुङि विकल्पेन परस्मैपदं भवति। केन सूत्रेण? परस्मैपदं केन सूत्रेण भवति? यह एव पठितं। परस्मैपद विधायकं सूत्रं द्युद्भ्यो लुङि, बहुवचन निर्देशात् द्युद्भ्यः अर्थात् द्युतादिभ्यः। अग्रे वक्ष्यते आचार्येण वृत् द्युतादिः सम्पूर्णः। द्युतादयः ये धातवः सन्ति तेभ्यः लुङि परस्मैपदं विकल्पेन भवति। अयं मिद धातुः द्युतादिः अस्ति, द्युतादिगण पठितः अस्ति। अतः मिद धातोः परस्यापि लुङः स्थाने परस्मैपदं विकल्पेन भवति। तत्र अच्लेः स्थाने अङादेशो भवति। पुषादि द्युताद्य लृदितः परस्मैपदेषु इति सूत्रेण। अतः परस्मैपदे रूपं भवति अमिदात्, अङित्वात् गुणाभावः। आत्मनेपदे चलेः सिचि गुणो भवति, रूपं भवति अमेदिष्ट। सर्वेषामेव द्युतादीनां धातूनां एवमेव लुङि लकारे रूपद्वयं भवति। लृङि अमेदिष्यत। एवं च मिद धातोः रूपाणि सर्वाणि उक्तानि। अग्रे धातुरस्ति, अत्र रूपं लिखितम् अपि अस्ति। मिमिदे इति तु रूपम् उक्तमेव। ततः अग्रे अमिदत् अमेदिष्ट लुङि लकारे रूपद्वयं स्मारितम्। अग्रे धातुरस्ति ङिष्विदा स्नेहन मोचनयोः। स्नेहने अर्थे मोचने च अर्थे अयं धातुः वर्तते। ङि इत्यस्य इत्संज्ञा अस्ति, आकारस्य इत्संज्ञा अस्ति। श्रोपदेशः अयं धातुरस्ति। धात्वादेः शः सः मूर्धन्यस्य षकारस्य स्थाने दन्त्यः सकारः आदेशो भवति। तेन लिटि लकारे इणः परस्य आदेश रूपस्य सकारस्य षत्वं भवति। रूपाणि लटि स्वेदते, उपधा गुणो भवति शपि परे। लिटि सिष्वेदे, अत्र अभ्यासे यः इकारः इण्, तस्मात् परः यः उत्तरखण्डस्य सकारः आदेशः अस्ति। अतः तस्य स्थाने षत्वं भवति आदेश प्रत्यययोः इत्यनेन। रूपं भवति सिष्वेदे। लुटि स्वेदिता, लिटि स्वेदिष्यते, लोटि स्वेदताम्, लङि अस्वेदत, विधिलिङि स्वेदेत, आशीर्लिङि स्वेदिशिष्ट। लुङि रूपद्वयम्। परस्मैपदे अङि अस्वेदात्, आत्मनेपदे अस्वेदिष्ट, लिङि अस्वेदिष्यत। मोहनयोः इत्येके केचन आचार्याः वदन्ति अयं धातुः स्नेहने मोहने च अर्थे वर्तते। मोचनस्य स्थाने मोहनम् अर्थः निगदितः। स्वेदते लटि रूपम् उक्तम्, सिष्विदे लिटि षत्वं दर्शितम्, अस्वेदात् लुङि, अस्वेदिष्ट आत्मनेपदे। ङिक्ष्विदा च इत्येके केचन आचार्याः वदन्ति यत् ङिष्विदा इत्यनेन सहैव ङिक्ष्विदा
अयमपि धातुरस्ति। तथैव ईत् वर्तते तथैव आदित् वर्तते। यथा स्विद् धातोः रूपाणि तथैव क्षुद् धातोः अपि रूपाणि। क्ष्वेदते, चिक्ष्विदे, क्ष्वेदिता, क्ष्वेदिष्यते, क्ष्वेदताम्, अक्ष्वेदत, क्ष्वेदेत, क्ष्वेदिशिष्ट, अक्ष्विदत्, अक्ष्वेदिष्ट, अक्ष्वेदिष्यत। लुंगी रूपम दर्शितम अक्ष्विदत् अक्ष्वेदिष्ट इति। अग्रे धातुरस्ति रुच दीप्तौ अभिप्रीतौ च। दीप्तौ अर्थे अपि वर्तते अयं धातुः, किंच अभिप्रीतौ अपि अर्थे वर्तते। अभिप्रीतेः अर्थः अस्ति प्रीति विषयी भवनम्। उदाहरणेन द्वयोः अर्थयोः भेदं स्वयमेव दर्शयति आचार्यः। रोचते सूर्य, अत्र रुच धातुः दीप्तौ अर्थे वर्तते। सूर्यः रोचते अर्थात दीप्यते, प्रकाशते। अत्र रुच धातोः अर्थः अस्ति दीप्तिः, प्रकाशः। किंच हरये रोचते भक्तिः, अत्र रुच धातुः अर्थः अस्ति अभिप्रीतिः, प्रीति विषयी भवनम्। भक्तिः प्रीति विषयो भवति। प्रीतिः हरौ वर्तते, हर्याश्रिता वर्तते, तस्याः प्रीतेः विषयः अस्ति भक्तिः। हरये किं रोचते, हरये भक्तिः रोचते। उदाहरणद्वयेन धातोः द्वावपि अर्थौ स्पष्टीकृतौ। प्रयोगाः लटि रोचते, रोचते, रोचेते, रोचन्ते, रोचसे, रोचेथे, रोचध्वे, रोचे, रोचावहे, रोचामहे। लिटि रुरुचे, रुरुचाते, रुरुचिरे, रुरुचिषे, रुरुचाथे, रुरुचिध्वे, रुरुचे, रुरुचिवहे, रुरुचिमहे। लुटि रोचिता, रोचितारौ, रोचितारः, रोचितासे, रोचितासाथे, रोचिताध्वे, रोचिताहे, रोचितास्वहे, रोचितास्महे। लिटि रोचिष्यते, रोचिष्येते, रोचिष्यन्ते, रोचिष्यसे, रोचिष्येथे, रोचिष्यध्वे, रोचिष्ये, रोचिष्यावहे, रोचिष्यामहे। लोटि रोचतां, रोचेतां, रोचन्तां, रोचस्व, रोचेतां, रोचध्वं, रोचै, रोचावहै, रोचामहै। लङि अरोचत, अरोचेतां, अरोचन्त, अरोचथाः, अरोचेतां, अरोचध्वं, अरोचे, अरोचावहि, अरोचामहि। विधिलिंगि रोचेत, रोचेयातां, रोचेरन्, रोचेथाः, रोचेयातां, रोचेध्वं, रोचेय, रोचेवहि, रोचेमहि। आशीर्लिंगि रोचिशिष्ट, रोचिषीयास्तां, रोचिषीरन्, रोचिशिष्ठाः, रोचिषीयास्तां, रोचिषीध्वं, रोचिषीय, रोचिषीवहि, रोचिषीमहि। लुङि रूपद्वयं परस्मैपदे अपि आत्मनेपदे अपि। परस्मैपदे अङि अरोचत, अरोचताम्, अरोचन, अरुचत, क्षम्यताम्। अङि गुणाभावो भवति, अंगहंगित्वात् गुणनिषेधो भवति। अतः अरुचत, अरुचताम्, अरुचन, अरुचः, अरुचतम्, अरुचत, अरुचम, अरुचाव, अरुचाम। आत्मनेपदे सिचि गुणो भवति। उपधा गुणे उकारस्य ओकारे अरोचिष्ट, अरोचिषाताम्, अरोचिषत, अरोचिष्ठाः, अरोचिषाताम्, अरोचिध्वम्, अरोचिषि, अरोचिष्वहि, अरोचिष्महि। लृङि अरोचिष्यत, अरोचिष्येताम्, अरोचिष्यन्त, अरोचिष्यथाः, अरोचिष्येताम्, अरोचिष्यध्वम्, अरोचिष्ये, अरोचिष्यावहि, अरोचिष्यामहि। लुङि रूपद्वयम् उक्तमस्ति। अरुचत परस्मैपदे, अरोचिष्ट आत्मनेपदे।
अग्रे घुट परिवर्तने, परिवर्तने अर्थे घुट धातु अस्ति। घोटते जुघुटे घोटिता घोटिष्यते घोटताम अघोटत घोटेत घोटिशिष्ट लुङि अघुटत अघोटिष्ट अघोटिष्यत। घोटते लटी जुघुटे लिटि अघुटत अघोटिष्ट लुङि रूपाणि युक्तानि। रुट लुट लुठ प्रतिघाते, घातम प्रतिघात प्रतिघात तस्मिन् अर्थे एते त्रयः धातवः सन्ति। त्रयाणां रूपाणि सहैव वक्तव्यानि। लटि रोटते लोटते लोठते, लिटि रुरुटे लुलुटे लुलुठे, लुटि रोटिता लोटिता लोठिता, लृङि रोटिष्यते लोटिष्यते लोठिष्यते, लिटि लोटि रोटताम लोटताम लोठताम, लङि अरोटत अलोठत अरोटत अलोठत, विधिलिङि रोटेत लोटेत लोठेत, आशीर्लिङि रोटिशिष्ट लोटिशिष्ट लोठिशिष्ट, लुङि अरुटत अलुटत अलुठत, आत्मनेपदे अरोटिष्ट अलोटिष्ट अलोठिष्ट, लृङि अरोटिष्यत अलोटिष्यत अलोठिष्यत। अरुटत अरोटिष्ट लुङि एकस्य धातोः रूपाणि रूपे रूपद्वयं ग्रन्थे उक्तमस्ति। अग्रे अस्ति शुभ दीप्तौ। दीप्तौ अर्थे अयमपि धातुरस्ति, यथा रुचिदीप्तौ तथैव शुभदीप्तौ। अयमपि प्रयोग बहुलः धातुः अस्ति, अतः एतस्यापि रूपाणि रुच धातुवत् वक्तव्यानि। शोभते शोभेते शोभन्ते, शोभसे शोभेथे शोभध्वे, शोभे शोभावहे शोभामहे इति लटि। लिटि शुशुभे शुशुभाते शुशुभिरे, शुशुभिषे शुशुभाते शुशुभिध्वे, शुशुभे शुशुभिवहे शुशुभिमहे, लुटि शोभिता शोभितारौ शोभितारा, शोभितासे शोभितासाते शोभिताद्वे, शोभिताहे शोभितास्महे शोभितास्महे, लिटि शोभिष्यते शोभिष्येते शोभिष्यन्ते, शोभिष्यसे शोभिष्येथे शोभिष्यद्वे, शोभिष्ये शोभिष्यावहे शोभिष्यामहे, लोटि शोभताम शोभेताम शोभन्ताम, शोभस्व शोभेताम शोभध्वम, शोभै शोभावहै शोभामहै, लङि अशोभत अशोभेताम अशोभन्त, अशोभथाः अशोभेताम अशोभध्वम, अशोभे अशोभावहि अशोभामहि, विधिलिङि शोभेत शोभेयाताम शोभेरन्, शोभेथाः शोभेयाताम शोभेध्वम, शोभेय शोभेवहि शोभेमहि, आशीर्लिङि शोभिशिष्ट शोभिषीयास्ताम शोभिषीरन्, शोभिशिष्ठाः शोभिषीयास्ताम शोभिषीध्वम, शोभिषीय शोभिषीवहि शोभिषीमहि, लुङि परस्मैपदे अशुभत अशुभतम अशुभन्, अशुभः अशुभतम अशुभत, अशुभम अशुभाव अशुभाम, आत्मनेपदे अशोभिष्ट अशोभिषाताम अशोभिषत, अशोभिष्ठाः अशोभिषाताम अशोभिध्वम, अशोभिषि अशोभिष्महि अशोभिष्महि, लृङि अशोभिष्यत अशोभिष्येताम अशोभिष्यन्त, अशोभिष्यथाः अशोभिष्येताम अशोभिष्यध्वम, अशोभिष्ये अशोभिष्यावहि अशोभिष्यामहि। किमुच्यते? अग्रे शुभ संचलने, संचलने अर्थे स्थान परिवर्तने अर्थे शुभ धातुः अस्ति। अस्यापि शुभ धातुवत् रूपाणि शोभते चुक्षुभे क्षोभिता क्षोभिष्यते क्षोभताम अक्षोभत क्षोभेत क्षोभिशिष्ट अक्षुभत
अक्षोभिष्ट रूपद्वयं लुङि अक्षोभिष्यत णभ तुभ हिंसायाम हिंसायाम द्वौ धातु वर्तेते तत्र प्रथमः णभ धातु णोपदेश णो न इति णकारस्य स्थाने नकारः आदेशो भवति द्वयोः धातुओः सहैव रूपाणि वक्तव्यानि नभते तोभते लिटि नभ धातोः नेभे नेभाते नेभिरे इत्वाभ्यास लोपो भवतः तुव धातोः तुतुभे तुतुभाते तुतुभिरे लुटि नभिता तोभिता लिटि नभिष्यते तोभिष्यते लोटि नभताम तोभताम लङि अनभत अतोभत विधिलिंगी नभेत तोभेत आशीर्लिंगी नभिशिष्ट तोभिशिष्ट लुङि अनभत अतुभत परस्मै पदे आत्मनेपदे अनभिष्ट अतोभिष्ट लिंगी अनभिष्यत अतोभिष्यत आद्यः अभावे अपि प्रथमः नव धातुः हिंसायाम अर्थे अपि वर्तते सहैव अभावे अर्थे अपि वर्तते अभवनम अभाव तत्र प्रमाणार्थम उदाहरणम उपन्यस्यते नभन्ता मन्यके समे मंत्रांशः अस्ति अस्मिन् मंत्रे नभन्ताम नभ धातोः लोटि लकारे प्रथम पुरुष बहुवचने प्रयोगः अस्ति नभन्ताम नभन्ताम अत्र नभ धातुः हिंसार्थकः नास्ति अपितु अभावार्थकः अस्ति इत्यत्र किं प्रमाणम् नभ धातुः प्रयोगस्तु मंत्रे वर्तते परंतु तत्र हिंसा अर्थो नास्ति अपितु अभावः अर्थोऽस्ति इत्यत्र अपि प्रमाणम् अपेक्ष्यते प्रमाणम् उपस्थाप्यते मा भूवन् नन्यके सर्वे इति निरुक्तम् निरुक्तकारः आचार्यो यास्कः अस्य अर्थं बिभृणोति अर्थं बिभृण्वन् वक्ति नभन्ताम् इत्यस्य अर्थः मा भूवन् मा भवन्तु माङ्गः प्रयोगे सर्वान् लकारान् बाधित्वा माङ्गि लुङ् लकारः भवति किञ्च अडागमस्य च निषेधोऽपि भवति न माङ् योगे अडाटो न स्तः अतः प्रयोगः अस्ति मा भूवन् अर्थात यदि माङ् न प्रयुज्यते अङ्गित मा प्रयुज्यते तर्हि मा भवन्तु इति प्रयोगः न भवन्तु इत्यर्थः नभन्ताम् इत्यस्य अर्थः विवृतः अस्ति मा भूवन् अर्थात न भवन्तु तेन किं सिद्धम् अत्र नभ धातुः अभावार्थकः अस्ति न हिंसार्थकः तत्र निरुक्तकारस्य व्याख्यानं प्रमाणम् अस्ति अतएव उक्तम् अभावे वर्तते नभ धातुः अनभत अनभिष्ट इति लुङि रूपद्वयम् उक्तम् तथैव तुभ धातोः अतुभत अतोभिष्ट इति रूपद्वयम् उक्तम् इमौ नभ तुभ धातु दिवादि क्रियादि च दिवादि गणे अपि पठितौ नभतुभ हिंसायां क्रियादि गणे अपि पठितौ नभतुभ हिंसायां दिवादौ रूपं भवति नभ्यति तुभ्यति क्रियादौ रूपं भवति नभनाति तुभनाति तत्र द्वयोः गणयोः परस्मैपदिनौ स्तः एतौ धातु अत्र तु आत्मनेपदिनौ वर्तेते श्रंसु ध्वंसु भ्रंसु अवस्रंसने अवस्रंसनम हिंदी भाषायां भवति खिसकना उपरितः अधः गमनम अथवा समस्थाने अपि स्थान परिवर्तनम अवस्रंसनम भवति तत्र अवस्रंसने अर्थे एते त्रयः धातवः सन्ति त्रयः अपि उदिताः सन्ति त्रिषु अपि धातुषु
अनुस्वारः वर्तते उपदेशे नकारः। नकारजावनुस्वार पंचमौ झलि धातुषु इत्युक्तेः। अतः नकारस्य लोपो भविष्यति आशीर्लिंगी। नहीं, आशीर्लिंगी नहीं, आशीर्लिंगी तो यासुट नास्ति, आत्मनेपदी धातुरस्ति, अपि तु सियुट वर्तते। नकार लोपो भविष्यति अंगी लुंगी लकारे, अंगी ङिति प्रत्यये परतः नकारस्य लोपो भविष्यति। त्रयाणां सहैव प्रयोगाः वक्तव्याः, रूपाणि वक्तव्यानि। लटि स्रंसते ध्वंसते भ्रंसते, लिटि सस्रंसे दध्वंसे बभ्रंशे, लुटि स्रंसिता ध्वंसिता भ्रंसिता, लिटि स्रंसिष्यते ध्वंसिष्यते भ्रंसिष्यते, लोटि स्रंसतां ध्वंसतां भ्रंसतां, लङि अस्रंसत अध्वंसत अभ्रंसत, विधिलिंगी स्रंसेत ध्वंसेत भ्रंसेत, आशीर्लिंगी स्रंसिशिष्ट ध्वंसिशिष्ट भ्रंसिशिष्ट। लुङि परस्मै पदे अंगी चले स्थाने अंगादेशे अंगांगित्वात् तस्मिन् परे नकारस्य लोपो भवति। अतः रूपाणि भवन्ति एतेषाम् अस्रसत् अध्वसत् अभ्रसत्। आत्मनेपदे अस्रंशिष्ट अध्वंशिष्ट अभ्रंशिष्ट, लिङि अस्रंशिष्यत अध्वंसिष्यत अभ्रंसिष्यत। त्रयाणां रूपाणि जातानि। ध्वंसु गतौ च, ध्वंसु धातुः गतौ अर्थे अपि वर्तते, अंगी न लोपः तदेव उक्तम्। अस्रसत् अस्रंशिष्ट लुङि रूपद्वयं परस्मैपदे अंगी परतः नकारस्य अनिदितां हलौघाया किङिति सूत्रेण लोपो भवति। नास्रसत् करिणां ग्रैवम् इति रघुकाव्ये अस्रसत् इति प्रयोगस्य उदाहरणम् अपि दत्तम्। रघुवंशे प्रयोगः अस्ति न अस्रसत्, लुङि लकारे स्रंसु धातुः प्रयोगः अस्ति। भ्रंशु इत्यपि केचित् पेठुः, केचन आचार्याः भ्रंशु इति दन्त्य सकारान्तस्य स्थाने भ्रंशु इति तालव्य सकारान्तम् अपि धातुं पठन्ति, तस्य स्थाने पठन्ति। भ्रंशु इत्यत्र सकारः दन्त्यः पठितः, अत्र अन्येषाम् आचार्याणां मते तत्र सकारः दन्त्यो नास्ति अपितु तालव्यो वर्तते। अत्र तृतीय एव तालव्यान्तः इत्यन्ये। तृतीयः भ्रंश धातुः, तृतीयः स एव तालव्यान्तः, अर्थात भ्रंश धातुः दन्त्यान्तः नास्ति तालव्यान्तः एव अस्ति इति एकं मतम्। अपरं मतं किं, दन्त्यान्तः अपि अस्ति तालव्यान्तः अपि अस्ति। अनयोः मतयोः अयं भेदो वर्तते। प्रथमं मते भ्रंशु इति दन्त्यान्तः अपि अस्ति, अभ्रंशु इति तालव्यान्तः अपि अस्ति। द्वितीय मते दन्त्यान्तो नास्ति तालव्यान्त एव अस्ति इति मतभेदेन उक्तम्। भ्रशु भ्रंशु अधः पत्ने इति दिवादो, दिवादिगणे भ्रशु धातुः वस्तुतः भ्रशु नास्ति भृशु अस्ति, तत्र भ्रंशु धातुश्च अधः पत्ने अर्थे वर्तेते। दिवादौ एतौ धातु वक्ष्येते, तत्र अधः पतनम् अर्थः अनयोः धातुओः वर्तते। भ्रंशु धातुः तु अत्र उक्तः मतभेदेन तालव्य सकारान्तः, परन्तु भृश धातुः अत्र नास्ति, तत्र दिवादौ आगमिष्यति। भवतु अत्रैव पाठ विरामो विधेयः। ओम शांति शांति शांति।